ॐ श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कृदन्ते कृत्यप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे सर्वादौ अस्माभिः सूत्रं पठितं वा निंसनिक्षनिन्दाम् अणत्वविशेषसम्बद्धम् इदं सूत्रं पठितं। तत्र निंसादिनान्नस्य णो वा स्यात् कृतिपरेति सूत्रस्य अर्थः पठितः। प्रणींसितव्यं प्रनींसितव्यम् इत्यादीनि उदाहरणानि अत्र दृष्टानि। ततः परं नभाभूपूकमिगमिप्यायि वेपाम् इति सूत्रं पठितं। भादिभ्यः कृन्नस्य णो न इति सूत्रस्य अर्थः दृष्टः। प्रभानीयं प्रभवनीयम् इत्यादीनि उदाहरणानि दृष्टानि। अत्र वार्तिकं पूधातोः विषये पठितं। पूञ एव इह ग्रहणम् इष्यते। पूनस्तु प्रवणीयः सोमः, तत्र तु णत्वं न निषिध्यते इति भावः। ततः ण्यन्तभादीनाम् उपसङ्ख्यानम् इति पठितं। भादिनाम् ण्यन्तानामपि अत्र उपसङ्ख्यानं कर्तव्यम्। अतः प्रभापनीयम् इत्यादिषु अपि णत्वाभावः अथवा णत्वनिषेधः ज्ञातव्यः इति भावः। ततः अनन्तरं प्रख्यानीयम् इत्यस्मिन् प्रयोगे णत्ववारणाय विशिष्टा काचित् युक्तिः अत्र दर्शिता। तत्र क्षायः शस्य यो वा इति उक्तं यद् तद् अणत्वप्रकरणोपरि तद्बोध्यं। नाम अणत्वप्रकरणानन्तरं तस्य त्रिपाद्यां स्थानम् अवगन्तव्यं। तेन किं यत्त्वस्य असिद्धत्वेन शकारव्यवधानान्नणत्वम् इति फलितं भवति इत्युक्तम्। अतः प्रख्यानीयम् इत्यत्र णत्वम् एवं युक्त्या वारितं। ततः सूत्रं पठितं कृत्यल्युटो बहुलं। नाम कृत्याः ये सन्ति ल्युट् च यः प्रत्ययः वर्तते ते बहुलं प्रवर्तन्ते। नाम क्वचित् नाम बहुलस्य अर्थं वयं जानीमः। अतः भावकर्मणोरेव अनयोः प्रवृत्तिः इति यदुक्तं तथा न, तद्भिन्ने स्थले अपि प्रवृत्तिः भवितुम् अर्हति इति तत्र अस्माभिः स्नान्त्यनेन स्नानीयं चूर्णम् इत्यत्र अनीयर् कृत्यः करणार्थे दृष्टः। दीयते अस्मै दानीयो विप्रः इत्यत्र अनीयर् सम्प्रदानार्थे दृष्टः। तदनन्तरम् अचो यत् इति सूत्रम् अस्माभिः पठितम्। अजन्तात् धातोः यत् प्रत्ययः स्यात् इति सूत्रस्य अर्थः दृष्टः। चेयं जेयम् इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः अज्जग्रहणं शक्यम् अकर्तुं नाम यत् इत्येतावदेव सूत्रं यदि क्रियते तदा तथापि सिद्ध्यति। नाम हलन्तेभ्यः अन्येभ्यः णेत् ऋहलोर्णेत् इत्यनेनैव सेत्स्यति। अत्र यत् तु भविष्यत्येव। अपि च योगविभागोऽप्येवं। नाम तव्यतव्यानीयर्यतः इति वक्तव्यस्य अपेक्षया योगविभागः यः कृतः वर्तते सोऽपि अशक्यः कर्तुं। नाम एकमेव सूत्रं कर्तुं शक्यते। तदेव उक्तं तव्यदादिष्वेव यतोपि सुपठत्वात् इति। ततः अग्रे अस्माभिः सूत्रं पठितम् ईद्यति इति। यतिपरे आतः ईत् स्यात् इति सूत्रस्य अर्थः दृष्टः। तत्र गुणे च सति देयं ग्लेयम् इति रूपद्वयमत्र दृष्टं। ततः वार्तिकमत्र पठितं तकिशसि चति यति जनिभ्यो यद्वाच्यः इति। अतः तक्यं शस्यं चत्यं यत्यं जन्यम् इत्यादीनि उदाहरणानि तत्र दृष्टानि। जनधातोः प्रकृते ग्रहणं तु स्वरार्थः भवति। नाम स्वरार्थं भवति। जनेः यद्विधिः स्वरार्थः भवति। यतः अन्यथापि रूपसिद्धिः भवितुम् अर्हति।
तत्र वृद्धिस्तु न भवति जनिवद्योश्चेति निषेधात् इत्युक्तं। ततः हनो वा यद्वधश्च वक्तव्यः इति अग्रे वार्तिकम् अस्माभिः पठितम्। हन इति धातोः विकल्पेन यत् इति प्रत्ययः तस्य वधादेशश्च वक्तव्यः इति वार्तिकस्य अर्थः दृष्टः। वध्य इति उदाहरणं साधितं। पक्षे तु अग्रे वक्ष्यते ण्यत् सः भवति घात्यः इति रूपं च पक्षे भवति इति तत्र उक्तम्। तदनन्तरं पोरदुपधात् इति अग्रिमं सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। पवर्गान्तात् अदुपधात् यत् स्यात् इति। अपि च तत्र उक्तं ण्यतोपवादः अयं ण्यत् इत्येतस्य अपवादः भवति इति। ततः तत्र शप्यं लभ्यम् इति उदाहरणद्वयम् अस्माभिः साधितम्। तदनन्तरं नाम प्रकृते ण्यत् अपि तु न भवति। कुतः? नानुबन्धकृतम् असारूप्यं अनुबन्धकृतम् असारूप्यं न भवति। अनुबन्धविनिर्मुक्तस्यैव असारूप्यतायाः निर्णयः क्रियते अथवा सारूप्यतायाः निर्णयः क्रियते इत्युक्तम्। ततः सारूप्यस्य निर्णयः क्रियते इति वक्तव्यम्। अस्तु, असारूप्यस्य निर्णयः क्रियते इति वक्तव्यं, क्षम्यतां। नाम सारूप्यता इति रूपम् अनपेक्षितं। नाम सारूप्यते श्नया एव सिद्धे। पुनः ततः भावार्थकः तल् इति कुतः विधेयः इति। अस्तु, तव्यदादयस्तु स्युरेव कुतः रूपभेदः अस्ति इति पठितं। तदनन्तरं नुं विधायकं सूत्रम् अस्माभिः अग्रे आरब्धम्। यि इति तस्य अर्थः दृष्टः। आङ्ः परस्य लभेर्नुं स्याद्यादौ प्रत्यये विवक्षिते इति सूत्रस्य अर्थः दृष्टः। सूत्रस्य तत्र अन्यविधः विचारः अत्र अस्माभिः कर्तव्यः वर्तते। नाम एतत् सूत्रं वयं पठन्तः स्मः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। पोरदुपधात् ननु शप्यं लभ्यम् इत्यत्र ऋहलो ण्यत् इति कदाचित् ण्यतपि स्यात्। यत् ण्यत् यतोः असारूप्येण वासरूप इत्यस्य प्रवृत्तेरित्यत आह। नानुबन्धकृतमसारूप्यमिति वासरूपसूत्रे भाष्ये स्थितमिदम्। अनुबन्धविनिर्मुक्तस्यैव असारूप्यं विवक्षितमित्यर्थः। प्रकृते च यत् ण्यतोरनुबन्धरहितयोः सारूप्यात् वासरूपविधेः अप्रवृत्तेः शप्यमित्यादौ ण्यदपवादो यदेवेति भावः इति तत्र। तदनन्तरमपि पङ्क्तिद्वयं पठितं खलु। आङो ञि इति तोनुं धातोः इत्यतो नुमिति लभेश्च इत्यतः लभेरिति च अनुवर्तते। तदाह आङ्ः परस्येति विवक्षिते इति ईति विषयसप्तमी इति भाष्ये स्पष्टम् इति एतावत्पर्यन्तः व्याख्याभागः च अत्र पठितः। अयम् अस्माकं क्रमे तृतीयः पाठः कृदन्ते कृत्यप्रकरणस्य सम्पन्नः अभूत्। अधुना तावत् अस्मत्क्रमे चतुर्थः पाठः अस्य कृदन्ते कृत्यप्रकरणस्य आरब्धो भवति। तत्र आङो इति सूत्रे अग्रे कः विचारः जायमानः अस्ति तद्वयं पश्यामः। व्याख्याता कथयति विवक्षिते इत्यस्य प्रयोजनमाह। तत्र मूलयुक्तं खलु यादौ प्रत्यये विवक्षिते किं प्रयोजनं नुमीकृते इति मूलयुक्तं खलु। नुमीकृते अदुपधत्वाभावात् ण्यदेव इति। यदि नुं कृतः तर्हि नुमीकृते सति तु अदुपधत्वं न भवति। अदुपधत्वाभावात् तत्र ण्यदेव प्रवर्तते इति व्याख्याता अग्रे कथयति यत् प्रत्यये विवक्षिते तत्प्रवृत्तेः प्रागेव
किमुच्यते? यत् प्रत्यये विवक्षिते तत्प्रवृत्तेः प्रागेव नुमि कृते अदुपधत्वाभावात् यत् प्रत्ययस्य अप्रवृत्तेः ण्यदेवित्यर्थः। एवं खलु ण्यदेव प्रवर्तते भावः। कथयति यति परे तु नुमि इत्यर्थे तु अदुपधत्वाभावात् क्षन्तव्य अदुपधत्वात् यदेव स्यात् न तु ण्यदिति भावः। अतः वस्तुतः प्रकृते तत्र यतः निवृत्त्यर्थं ण्यत् अत्र आश्रीय नाम अत्र विवक्षिते इति एतादृशः अर्थः क्रियते इति भावः। सम्यक्। तत्र उदाह्रियते आलभ्यो गौः इति। एवं खलु इति भावः। तत्र आङ् उपसर्गपूर्वक नैव आलम्भ्यो गौः इति आङ् उपसर्गपूर्वक लभधातोः यति विवक्षिते नुम् भवति। नुम् जातः खलु। इदानीं नुमि सति नुमः अनुस्वारः भवति, परसवर्णत्वं भवति, मकारः श्रूयते। इदानीं नुमि सति अर्थात् मकाररूपे नुमि सति अदुपधत्तुं नास्ति तर्हि पौरोदुधादित्यनेन यदपि न भवति, णदेव भवति। आलभ्यः ण्यतः य इति अवशिष्यते। आलम्भ्यः गौः इति भवति। स्पर्शनीयः इत्यर्थः। आङ् उपसर्गपूर्वक लभधातोः स्पर्शार्थः भवति। एवं खलु। केचन कर्तनार्थमपि अत्र स्वीकुर्वन्ति, तेषां युक्तिः तु द्रष्टव्या। अस्तु। आम्, तर्हि अग्रे कथयति व्याख्यातः यद्यपि यत् ण्यतोर्न रूपभेदः न भवति, यद्वा भवेत् ण्यत् वा भवेत्, तथापि ण्यति कृते तित्स्वरितम्। एवं खलु। कथयति ण्यति कृते तित्स्वरितम् इति स्वरितत्वं नाम स्वरितत्वं नाम स्वरितस्वरः अत्र लब्धः भवति ण्यति कृते। कथयति यति तु यतो नावः इति आद्युदात्तत्वमिति स्वरभेदः इति फलम्। अतः तित् स्वरः प्रकृते स्वरितः अत्र अपेक्षितः, स्वरितस्वरः अत्र अपेक्षितः इति कृत्वा प्रकृते एवं युक्त्या यत् वार्यते ण्यदेव च अत्र प्राप्यते अथवा विधीयते ऋहलोर्ण्यत् इत्यनेन। यद्यपि तत् सूत्रं न पठितं, पठिष्यते अग्रे अस्माभिः। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। अधुना वयम् अग्रिमं सूत्रमत्र पठामः। अग्रिमं सूत्रं साप्तमिकमेव भवति, षट्षष्टितमं सूत्रं भवति। उपात् प्रशंसायाम् इति। प्रकृतसूत्रे द्वे पदे भवतः। उपात् इति एकं प्रथमं पदं, द्वितीयं पदं प्रशंसायाम्। उपात् इति पञ्चम्यन्तं भवति। उप इति अकारान्तस्य शब्दस्य पञ्चमी विभक्तेः एकवचनमिदं भवति। प्रशंसायाम् इति तु प्रशंसा इति आकारान्तस्य स्त्रीलिङ्गे सप्तम्यां विभक्तौ एकवचने सिद्धं भवति। समीचीनम्। वयं द्रष्टुं शक्नुमः यत् अष्टाध्याय्याम् अव्यवहितम् अग्रिमं सूत्रं साक्षात् वर्तते आङोयि इत्यतः अनन्तरम्। इदितो नुम् धातोः इत्यतः नुम्, लभेश्च इत्यतः लभेः, आङोयि इत्यतः इ इति च अनुवर्तते। व्याख्याता अत्र किं कथयति इति पश्यामः। मूले सूत्रार्थः नोक्तः स्पष्टत्वात् वयं व्याख्यायाम् अस्य सूत्रस्य अर्थं पश्यामः। तत्रोक्तम् उपात् परस्य लभेः नुम् स्यात्। समीचीनं। पूर्वं तु आङः परतः विद्यमानस्य लभेः नुम् इत्युक्तं। प्रकृते उपात् परस्य लभेः नुम् स्यात् यादौ प्रत्यये विवक्षिते, नाम यकारादिः प्रत्ययः विवक्षितः भवति यदा तदा, परन्तु प्रशंसायां गम्यमानायाम् इत्यर्थः। प्रशंसार्थः तत्र भवति। तत्र उदाह्रियते उपलम्भ्यः साधुरिति। एवं खलु।
साधुः उपलम्भ्य, अत्र पश्यन्तु, उपसर्गः वर्तते, लभधातुः वर्तते, ततः परतः प्रकृते यकारादिः प्रत्ययः भवति, तदेव अत्र विवक्षातः ण्यदेव अत्र प्राप्तः भवति इति भावः। कोऽर्थः व्याख्यातः समीपे प्राप्यः इत्यर्थः। साधुशब्दात् प्रशंसा गम्यते। एवं खलु, नाम साधोः सामीप्यं खलु कर्तव्यं भवति अस्माकं ज्ञानाभिवृद्धिः भवतु, अस्माकं आध्यात्मिकविकासः भवतु, तदर्थं साधुजनः अनुसर्तव्यः भवति। अतः प्रशंसा अत्र वर्तते। साधुशब्दात् प्रशंसा गम्यते इति व्याख्याता कथयन् अस्ति। व्याख्याता कथयति अग्रे, इहापि नुमीकृते अदुपधत्वाभावाद् ण्यदेव न तु यत् इति अस्माभिः अवगन्तव्यं। स्वरे विशेषः पूर्ववत्, स्वरगतः विशेषस्तु यथा पूर्वं विचारितः तद्वदेव अत्रापि भवति इति भावः। ततः अग्रे अस्मिन् सूत्रे तु एतावानेव विशेषः भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रिमं सूत्रं भवति शकिसहोश्च नैव, ततः पूर्वं मूले दलकृत्यम् अस्ति खलु, तदपि द्रष्टव्यं खलु। तत्रोक्तं स्तुतौ किम् इति, एवं खलु। उपलब्धुं शक्यं नैव, उपलब्धुं शक्यः उपलभ्यः। प्रकृते प्रशंसार्थः नाम स्तुत्यर्थः नास्ति इति कृत्वा प्रकृते तु स्तुत्यर्थः नास्ति, तस्य उपलाभार्थः वर्तते। अतः उपलब्धुं शक्यः उपलभ्यः नाम स्तुतिभिन्नार्थः, प्रशंसभिन्नार्थः प्रकृते, प्रशंसा भिन्नार्थः प्रकृते वर्तते इति कृत्वा नुं नात्र भवति इति भावः। सम्यक्, अस्तु, अग्रिमं सूत्रं पठामः। शकिसहोश्च इत्यस्ति। शकिश्च शकिसहोः इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः द्विवचनान्तं भवति। एवं खलु। व्याख्याता कथयति पञ्चम्यर्थे षष्ठी अत्र अस्ति इति। च इति अव्ययपदं भवति। शकिश्च सहश्च, शकिश्च सह च, शकिसहौ तयोः, शकिसहोः इति। अग्रे कथयति आभ्यां यदित्यर्थः। शकि शक् सः आभ्यामपि यत् भवति, कथयति ण्यतोपवादः। अतः शक्यं सह्यम् इति उदाहरणमत्र भवति। तदेव भावे कर्मणि यथा यथं धातोः अकर्मकत्वं सकर्मकत्वं वा पुरस्कृत्य ज्ञातव्यम्। सम्यक्, भावे कर्मणि वा अनयोः प्रयोगः ज्ञेयः इति भावः। अस्मिन् सूत्रे तावानेव विशेषः वर्तते। अग्रिमं सूत्रं पठामः। व्याख्याता कथयति गदमद, मूले पश्यामश्चेत् गदमदचरयमश्चानुपसर्गे इत्यस्ति। तत्र गदमदचरयमः इति सूत्रे प्रथमं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। च इति अव्ययपदं भवति, अनुपसर्गे इति च सप्तम्यन्तं पदं भवति। तत्र व्याख्याता कथयति गदमदचर यम् येषां चतुर्णां द्वन्द्वः, नाम गदश्च मदश्च चरश्च यञ्च, गदमदचर यमः, गदमदचर यम्, तस्मात् गदमदचर यमः। अग्रे न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे इत्युच्यते। एवं खलु। अनुपसर्गे इति सप्तमी पञ्चम्यर्थे, प्रकृते सप्तमी पञ्चम्यर्थे वर्तते, तद् व्यत्ययेन भवति। एवं खलु। कोऽर्थः वदति एभ्यः अनुपसर्गेभ्यः यदित्यर्थः। नाम उपसर्गः यदा न भवति, नाम उपसर्गात् परतः एते यदा न भवन्ति तदा यत् प्रत्ययः भवति, तद् भावकर्मणोः। व्याख्याता कथयति ण्यतोपवादः।
अतः गदधातोः यति गद्यं, मदधातोः मद्यं, चरधातोः चर्यम् इति उदाहरणानि। व्याख्याता कथयति उपसर्गात् ण्यदेव प्रगाद्यम् इति कथयति। उपसर्गपूर्वात् गदधातुः चेत् तत्र ण्यदेव भवति, अतः प्रगाद्यमिति रूपं सिद्धं भवति। समीचीनं। ततः अत्र वार्तिकं पठ्यते। व्याख्याता कथयति चरेराङि चागुराविति मूले पश्यामश्चेत् चरेराङि चागुरौ इत्यस्ति। व्याख्याता कथयति वार्तिकमिदं, वार्तिकस्य पदच्छेदं पश्यामः। चरेः पञ्चम्यन्तम् इकारनिर्देशः अस्ति, आङि इति सप्तम्यन्तं भवति, च इति अव्ययं भवति, अगुरौ इति सप्तम्यन्तं भवति, न गुरुः अगुरुः तस्मिन् अगुरौ इति। कोऽर्थः? व्याख्याता कथयति आङि उपसर्गे सत्यपि चरेः यत् स्यात् अगुरौ इत्यर्थः इति भावः। तत्र उदाह्रियते आचर्यो देशः। इदानीं देशः गुरुः न भवति खलु, गुरुभिन्नः भवति। तर्हि अत्र चरधातुः नाम गत्यर्थकः भक्षणार्थकः च भवति, चरगतिभक्षणयोः। अतः आचर्यो देशः कोऽर्थः? गन्तव्यः इत्यर्थः। एवं खलु। अग्रे कथयति आचार्यो गुरुरिति मूले उक्तं खलु, अगुरौ किम् आचार्यो गुरुः, आचार्यो इति न आचार्यो गुरुः कथयति शुश्रूषणीयः इत्यर्थः। तर्हि प्रकृते तु आचार्यो गुरुः इत्यत्र तु ण्यत् एव भवति खलु, ऋहलोर्ण्यत् इति पठिष्यते अग्रे। आचार्यः गुरुः भवति इति भावः। शुश्रूषणीयः तस्य सर्वदापि शुश्रूषा कर्तव्या, श्रोतव्यः सः इति। अग्रे कथयति ननु पौरोदुपधात् इत्येव सिद्धे यमेः इह ग्रहणं व्यर्थमित्यतः आह यमेर्नियमार्थम्। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति खलु, अतः यं धातोः विषये अत्र यं धातोः ग्रहणं प्रकृते नियमार्थं भवति। कः नियमः? व्याख्याता कथयति अनुपसर्गादेव यमेर्ण्यदिति नियमार्थम् इत्यर्थः। तत्फलमाह सोपसर्गान् मा भूत् इति। सोपसर्गान् मा भूत् प्रयाम्यम्। एवं खलु मानव। अतः अनुपसर्गे इत्युक्तं। कथयति अग्रे व्याख्याता कथयति ननु अनियम्यस्य नियुक्तिः इत्यत्र त्वया नियम्या ननु दिव्यचक्षुषा इत्यादौ च निपूर्वाद् यमेः कथं यत् अनुपसर्गात् इति निषेधात् इत्यतः आह निपूर्वात् स्यादेवेति। मूले उक्तं खलु निपूर्वात् स्यादेव। कुतः? कथयति यदिति शेषः कुत इत्यतः आह तेन तत्रेति। मूले पश्यन्तु तेन तत्र न भवेद् विनियम्यम् इति वार्तिकप्रयोगात्। नाम अस्मिन् प्रयोगे अस्मिन् वार्तिके एवं प्रयोगः कृतः वर्तते इति भावः। अतः तद् वार्तिकप्रयोगम् आश्रित्य वयम् अन्यत्रापि उदाहरणानि यत् प्रत्ययान्तानि सोपसर्गाणि प्रयोक्तुं शक्नुमः इति भावः। एवं खलु प्रकारान्तरेण समाधत्ते किं नियमे साधुरिति वेति। मूले उक्तं खलु नियमे साधुरिति वा। व्याख्याता कथयति यमः समुपनिविशु च इति निपूर्वाद् यमेर्भावे अप्रत्यये नियमशब्दः।
नियमे साधुरित्यर्थे तत्र साधुः इति प्राग्हितीये यत् प्रत्यये नियम्य शब्दः व्युत्पाद्यः इत्यर्थः। नाम तत्र यमः समुपनिविशु च इति पूर्वकात् यमेः भावे अप् प्रत्यये द्वारा नियमशब्दः आदौ निर्मातव्यः। तर्हि नियमे साधुः इत्यस्मिन् अर्थे तत्र साधु इत्यनेन तत्र साधु इति तद्धिते प्राग्हितीये यत् प्रत्यये पुनः नाम तद्धिते यत् प्रत्ययः नियमशब्दात् तत्र कर्तव्यः। नियम्येति शब्दः व्युत्पादयितुं शक्यते इति भावः। सम्यक् तदेव एतेन अनियम्यस्य नायुक्तिः त्वया नियम्या ननु दिव्यचक्षुषा इति व्याख्यातम्। नियमे साधुरिति वा इति च मूले उक्तमेव। अतः एवं प्रकारान्तरेणापि नियम्य इति शब्दः सोपसर्गः अपि यदन्तः साधयितुं शक्यः इति भावः। एवं खलु नियमेः नियमार्थम् इत्युक्तं खलु। वस्तुतः सोपसर्गान्मा भूत् इति अन्येषां धातूनां विषये अपि गम्यते एव खलु विषयः। अनुपसर्गे इति ग्रहणे सत्येव जायते खलु विषयः, नाम गद मद चर इति। एवं खलु तत्र व्याख्यात्रा किमुक्तं ननु स्फोरुदुदाद् इत्येव एवं सत्यं सत्यं पोरुदुदाद् इत्यनेनैव यत् सिद्ध्यति खलु अत्र यमे हि ग्रहणं व्यर्थम् इति कथयति। तर्हि नियमार्थं किं नाम अनुपसर्गादेव सत्यं सत्यं सम्यक् स्पष्टः एव अस्ति विषयः। परन्तु अन्येषां नाम उपसर्गपूर्वकत्वादपि केचन प्रयोगाः सिद्ध्यन्ति नियम्यम् इत्यादयः अथवा नियम्या, तेषाम् अत्र युक्तिद्वयं प्रदर्शितं प्रयोगसाधनाय। नाम तत्प्रयोगद्वयस्य साधनाय अत्र युक्तिद्वयं दर्शितम् इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे प्रकृते भवति इति भावः। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति। अवद्यपण्य मूले पश्यामश्चेत् सूत्रम् इत्थं भवति। समग्रं सूत्रम् अवद्यपण्यवर्या गर्ह्यपणितव्या निरोधेषु। पुनः पठामि। अवद्यपण्यवर्या गर्ह्यपणितव्या निरोधेषु इत्यस्ति। तत्र सूत्रे द्वे पदे स्तः, द्वे पदे अत्र अवगन्तव्ये। तत्र अवद्यपण्यवर्याः इति प्रथमं पदं वर्तते। शाकल्यलोपव्यवस्थया विसर्गः न श्रूयमाणः वर्तते, यलोपव्यवस्थया। अस्तु इति प्रथमाविभक्तेः बहुवचनान्तं भवति। ततः गर्ह्यपणितव्या निरोधेषु इति अग्रिमं पदं वर्तते। इदं तावत् सप्तम्यन्तं वर्तते। सप्तमीविभक्तेः बहुवचनान्तम् इदं पदं भवति। सम्यक्। तत्र प्रथमस्य अस्य पदस्य विग्रहं पश्यामः। व्याख्याता कथयन्नेव अस्ति। अवद्यपण्यवर्य येषां द्वन्द्वात् प्रथमा बहुवचनं, नाम अवद्यश्च पण्यन् अवद्यञ्च पण्यञ्च एवं खलु। वर्यश्च अवद्यपण्यवर्याः तेषाम् अवद्यपण्यवर्या क्षन्तव्यं ते अवद्यपण्यवर्याः इतरेतरयोगद्वन्द्वः भवति। अग्रे कथयति गर्ह्यपणितव्य अनिरोध येषां द्वन्द्वात् सप्तमी बहुवचनम्। एवं खलु। तत्र कथं विग्रहः? गर्ह्यञ्च पणितव्यञ्च अनिरोधश्च इतरेतरयोगद्वन्द्वः प्रकृते अपि भवति इति भावः। ततः गर्ह्यपणितव्या निरोधेषु सप्तम्यन्तम् इत्युक्तमेव। अचो यत् इत्यतः यत् इत्यनुवर्तते धातोः प्रत्ययः परश्च इत्यादिकं सर्वमत्र भवति, नाम सम्बध्यते इति भावः। अग्रे कथयति अवद्यादयः त्रयः
नाम व्याख्याता कथयन्नस्ति सूत्रार्थम् अवद्यादयस्त्रयः क्रमात् गर्ह्यादिषु त्रिषु अर्थेषु निपात्यन्ते इत्यर्थः। नाम अवद्यशब्दः गर्ह्यार्थे निपात्यते यत् प्रत्ययान्तः, पण्यशब्दः पणितव्यार्थे निपात्यते यत् प्रत्ययान्तः, वर्यशब्दः अनिरोधार्थे निपात्यते यत् प्रत्ययान्तः इति भावः। समीचीनम् इति कश्चन विशेषः सूत्रार्थे भवति। अग्रे उदाहरणानि द्रक्ष्यन्ते, ततः पूर्वं कश्चन विषयः उच्यमानः अस्ति। व्याख्याता कथयति ननु वदः सुपि क्यप्चा इत्येव सिद्धे अवद्यग्रहणं व्यर्थम् इत्यतः आह। वदः सुपि क्यप् च इति अग्रे पठिष्यते। क्यप् इति प्रत्ययः तेन विधीयते। एवं खलु। तेनैव सिद्धे प्रकृते किमर्थम् अवद्यग्रहणं कर्तव्यम् इत्यतः किमाह नञ्युपपदे इति मूले पश्यन्तु। वदेः नञ्युपपदे, वदेः नञ् उपपदे, नञ् अस्ति खलु, तत्र न वद्य अवद्य न नञः अ इति श्रूयते अवद्य इत्यत्र। कथयति वदः सुपि क्यप् च इति यत् क्यपोः प्राप्तयोः यदेव, यत् क्यपोः नाम उभौ अपि प्राप्तौ तत्र यदपि क्यबपि। कथयति यदेव, कथयति सोऽपि गर्हायाम् एव इति उभयार्थं निपातनम्। उभयार्थं नाम विषयद्वयमत्र वर्तते। एकं किं मूले स्पष्टमुक्तमस्ति इति यत् क्यपोः प्राप्तयोः यदेव भवतु। वदः सुपि क्यप् च यतत्र च ग्रहणसामर्थ्यात् यतः अपि विषयः भवति, अतः यदेव भवतु इत्येकं। सो अपि च सः अपि न, सः यदपि गर्हायामेव भवतु इति उभयविषयार्थं नाम उभयविषयार्थं प्रकृते इदं निपातनं कृतं वर्तते इति भावः। समीचीनम्। ततः उच्यते अवद्यं पापम् उदाह्रियते। अवद्यं पापं व्याख्याता कथयति गर्हितत्वात् अवाच्यमित्यर्थः, न वक्तव्यं पापं भवति इति भावः। इदं पापम् अवद्यं वर्तते, न वक्तव्यम् इति भावः। वदव्यक्तायां वाचि इति खलु। नञोपपदत्वात् वदधातोः अत्र यत् भवति इति भावः। सम्यक्। गर्हे एव इदं भवति। अग्रे कथयति अनुद्यं गर्हे किम् अनुद्यङ्गुरु नाम, एवं खलु। अत्र गर्हार्थः नास्ति। व्याख्याता तदेव कथयति अत्र नै उपपदे वदः सुपि इति क्यपि वचिसोपि यजादीनां किति इति सम्प्रसारणे रूपं वचन अनर्हम् इत्यर्थः। गर्हार्थः नास्ति अत्र। वचनानर्हं नाम न वक्तव्यम् इति अर्थः प्रकृते वर्तते। एवं खलु। नाम गुरोः नाम न वक्तव्यः, न वक्तव्यम् इति अर्थः तत्र वर्तते। नाम तद् मूले अपि कथितं खलु तद्धि न गर्ह्यं वचन अनर्हं च। एवं खलु। तद् गर्ह्यं नास्ति नाम निन्दितं नास्ति। किं निन्दितं नास्ति? गुरोः नाम निन्दितं नास्ति इति। वचन अनर्हञ्च, परन्तु तस्य वयं वचनम् अर्थात् कथनमपि न कुर्मः इति भावः। तदेव अग्रे व्याख्याता कथयति अत्र गर्हायाः अप्रतीतेः यदेवेति न नियमः इति भावः, परन्तु तत्र ण्यदपि भवति, यदपि भवति ण्यदपि भवति। अवद्यङ्गुरुनाम इत्यपि भवितुमर्हति, अनुद्यङ्गुरुनाम इत्यपि भवितुमर्हति, परन्तु गर्हार्थः चेत् गम्यमानः तर्हि तु यदेव भवति इति भावः।
सम्यक् व्याख्यातमस्ति। ननु गुरुनाम्नः अगर्ह्यत्वात् कथं वचनानर्हत्वम् इत्यतः तद्धीनगर्ह्यं वचनानर्हञ्च कुत इत्यतः तत्र स्मृतिवाक्यं किञ्चन वर्तते। किम् आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यकलत्रयोः इत्यस्ति। कोऽर्थः? आत्मनाम नाम काचित् स्मृतिः अस्ति, स्मृतेः इदं वाक्यं वर्तते। आत्मनाम आत्मनः नाम न वक्तव्यम्। न गृह्णीयात् इत्यत्र अस्ति अन्वयः। आत्मनाम न गृह्णीयात्, तस्य ग्रहणं न कृतं, नाम तस्य कथनं न कर्तव्यम्। एवं गुरोः नामपि न वक्तव्यम्। नामातिकृपणस्य च, अतिकृपणस्य नामपि न वक्तव्यम्। अपि च ज्येष्ठापत्यकलत्रयोः, ज्येष्ठः पुत्रः यः भवति तस्य नामपि न वक्तव्यम्। कलत्र नाम अपि न वक्तव्यं। कलत्र नाम पत्नी, पत्न्याः नाम अपि न वक्तव्यम्। किमर्थं न वक्तव्यम् इत्यत्र तु देशकालपरिस्थित्यनुसारं समन्वयनं कर्तव्यम्। कदाचित् आत्मनः नाम न वक्तव्यम् इत्यत्र अभिप्रायः एवं स्यात्, सर्वत्र आत्मनः नाम उच्यते यदि, तर्हि अहंभावः नागच्छेत्, मया कृतम् इति। गुरोः नाम तस्मिन् आदरभावः भवति। आचार्यः अस्माकम् आदरपूर्वकतया गृह्यते चेत् क्लेशो नास्ति, अथवा आत्मनामपि सप्रयोजनकः उच्यते चेत् क्लेशो नास्ति। परन्तु अत्र स्मृतिवाक्यस्य एवम् अर्थः तत्र कथनीयः, नाम अर्थसमन्वयनं कर्तुं यत्नः कर्तव्यः। नाम अतिकृपणस्य च, अतिकृपणः जनः कश्चन भवति यदि, तस्यापि नाम न वक्तव्यम्। इदानीं तस्य नाम किमर्थं न वक्तव्यं तत्तु चिन्तनीयम्। अथवा कदाचित् तादृशः सन्दर्भः, तादृशं प्रकरणं स्यात्, यत् अतिकृपणस्य नाम उक्त्वा कदाचित् जनः चिन्तयेयुः, ओह् एषः तस्य सम्पर्के भवति, तस्य सम्बन्धे अस्ति, तस्य सम्बन्धी वा अस्ति, अतः मामपि कृपणवदेव तेऽपि पश्येयुः इति। अतः तदपेक्षया तस्य नामोच्चारणमेव न भवति। आम्, सप्रयोजनकं कदाचित् तु भवितुमर्हति। अपि च ज्येष्ठापत्यस्य, ज्येष्ठापत्यभूतः यः भवति तस्यापि नाम न वक्तव्यम् इति उच्यते। अन्येषां वक्तुं शक्यते। अतः का युक्तिः तत्तु अत्र तु द्रष्टव्यम्। कलत्र पत्न्याः नामपि न वक्तव्यम् इति स्मृतौ उक्तं वर्तते। परन्तु तत्र धातूनाम् अनेकार्थाः भवन्ति, अनेकार्थः भवति। अतः अनुद्यन्नाम इत्यत्र न वक्तव्यम् इत्येव अर्थः ग्राह्यः इत्यपि न स्यात्। तत्र गर्हार्थः नास्ति तावदेव। अवद्यं पापम् इत्यत्र तस्तु गर्हार्थः वर्तते। अनुद्यनाम इत्यत्र गर्हार्थः नास्ति। नाम गुरोः नाम कस्मिंश्चित् सन्दर्भविशेषे न वक्तव्यम् इति सामान्यतया कथनं तत्र वर्तते इति भावः। सर्वात्मना गुरोः नाम एव न वक्तव्यम् इति तु नास्ति। सम्यक्। आम्, केचन अपि च मतान्तरमपि अत्र कथयामः। केचन अत्र दृढम् इदमेव, नाम स्मृतिवचनस्य अपि च सूत्रस्य अत्र दलकृत्यस्य सूत्रस्थं दलकृत्यम् उपादाय केचन प्रकृते इत्थमेव कथयन्ति। नाम आत्मनाम गुरोः नाम कृपणादिकस्य च नाम इत्यादिकं न वक्तव्यम् इत्येव ते कथयन्ति। परन्तु तत्र कियत् सार्थक्यम् अथवा प्रयोजनम् अथवा तत्र विज्ञानभावः वर्तते इति तु द्रष्टव्यं, चिन्तनीयम् एव। अपि च स्मृतिविशेषः एषः, न तु वेदविषयः। क्वचित् बहुषु विषयेषु स्मृति
श्रुत्योः विरोधोऽपि भवति, तत्र स्मृतिः त्यज्यते अपि। अस्तु, यद्यपि सः त्यागः स्वीकारः इति विषयः नास्ति, सद्यः तु विषयः कौमुद्याः अवगमनविषयः वर्तते। ततः पश्चात् वयं कथञ्चिदपि अत्र निर्णयं नाम व्यावहारिकं निर्णयं कर्तुं शक्नुमः। सम्यक् इति अवद्यशब्दविषये गरहार्थे अत्र विशेषः दृष्टः। अग्रे पश्यामः। पण्यागौरिति इत्यस्ति खलु मूले। पण्यागौः, पण्यशब्दः निपात्यते पणितव्यार्थेषु, एवं खलु। तत्र व्याख्याता कथयति किं, पणधातोः व्यवहारार्थकात्, व्यवहारार्थकः भवति अयं धातुः, यन्निपात्यते इति भावः, नाम यत् इति प्रत्ययः निपात्यते, तस्य निपातनं क्रियते इति भावः। सम्यक्। अग्रे गच्छति, यद्यपि पणव्यवहारे स्तुतौ च इति धातोः अर्थद्वयमस्ति, तथापि पण्यशब्दस्य प्रयोगबलेन व्यवहर्तव्य एव, न पण्यशब्दस्य व्यवहर्तव्यः एव रूढत्वात् इह व्यवहारार्थकः एव गृह्यते, तदाह व्यवहर्तव्या इति मूले उक्तं खलु। व्यवहर्तव्या इत्यर्थः नाम तस्याः क्रयणं स्वीकरणम् इत्यादि परः व्यवहारः कर्तव्यः इति अर्थः अत्र ग्राह्यः। तद् व्याख्याता अग्रे कथयन्नपि अस्ति साक्षादेव, क्रेतव्या इत्यर्थः इति। समीचीनम्। अग्रे कथयति, पाण्यमन्यत् इति मूले उक्तं खलु। पाण्यम् अन्यत् कथयति, ण्यति उपदः वृद्धिरिति भावः। कथयति व्यवहर्तव्यात् अन्यदित्यर्थः, तदाह स्तुत्यमित्यर्थः। तर्हि पाण्यमित्येतस्य को अर्थः, स्तुत्यम्, अत्र ण्यत् भवति इति अर्थः प्रकृते वर्तते। सम्यक्। ततः अग्रे कथयति, इदानीं तृतीयः विषयः अवशिष्टः खलु। वर्यशब्दः अनिरोधार्थे गम्यमाने निपात्यते। तत्र कथयति, को नाम अनिरोधः इति कथयति। व्याख्याता मूलं प्रति इङ्गितं करोति, अप्रतिबन्ध इति। मूले पश्यामश्चेत् तत्र वाक्यम् उच्यते, अनिरोधो प्रतिबन्धः, अनिरोधः अप्रतिबन्धः इत्युच्यते। तस्मिन् विषये वृङः यत्, नाम अप्रतिबन्धार्थे वृङ् धातोः यत् इति प्रत्ययः प्रकृते निपात्यते इत्यर्थः। व्याख्याता कथयति अनियमः इत्यर्थः। अनिरोधः नाम अप्रतिबन्धः, अनियमः इति भावः। वृङः यदिति कथयति, वृङ् सम्भक्तौ इति क्रय्यादिकस्य एव ग्रहणं, नाम क्रयादिगणे यः धातुः पठितः तस्य एव प्रकृते ग्रहणं भवति इति भावः। कथयति न तु ऋयवर्णे इत्यस्य अनिरोधरूपार्थस्य सम्भक्तिवाचित्वे एव सामञ्जस्यादिति भावः। कथयति शतेन वर्या कन्या इति। तत्र व्याख्याता कथयति, पुरुषशतेन परिगृहीतुम् अर्हा, एवं खलु। नाम पुरुषशतेन यस्याः परिग्रहणं कर्तुं शक्यते तादृशी कन्या, न तु केनचन एकेन एव पुरुषेण इति भावः। कथयति अनेन एव वरणीया इति नियमः नास्ति इत्यर्थः। नाम अनेन नाम कश्चन एकः वर्तते, तेन एव वरणीया इति नियमः नास्ति। सम्यक्। नाम अनिरोधः अप्रतिबन्धः प्रकृते वर्तते इति कन्यायाः विषये एव न, विषयान्तरे अपि वयम् अत्र उदाहरणं वक्तुं शक्नुमः, एवं खलु इति उदाहरणं। प्रत्युदाहरणविषये अग्रे कथयन्नस्ति। वृत्त्या अन्या इत्युच्यते। व्याख्याता कथयति अनुरूपेण वरणीया इत्यर्थः।
नाम रूपं दृष्ट्वा रूपयोग्यतां वीक्ष्य वरणीया इति कथयति। एतिस्तुषास् रुदृजुषः क्यप् इति क्यपि तुक् क्व वृत्त्या इत्यत्र सम्यक् कथयति। अत्र अनियमस्य अप्रतीतेः न यत् इति भावः। नाम अत्र अनिरोधार्थः न गम्यमानः वर्तते, अतः यत् प्रत्ययः न भवति, अपि तु ण्यत् एव भवति इति भावः। अग्रे कथयति अत्र वर्याशब्दस्य स्त्रीलिङ्गस्य ग्रहणात् पुंसि वार्याः ऋत्विजः इति वृत्तिः। नाम वृत्तिग्रन्थे एवं तत्र पुंसि अपि उदाहरणं प्रदत्तं वर्तते इति भावः। एवं खलु। ततः वार्या नाम पुंसि, नाम तत्र वृत्तौ अपि तत्र वृत्तेः अपि अभिप्रायः ग्राह्यः। नाम तत्र वर्या इति स्त्रीलिङ्गस्य ग्रहणं कृतं वर्तते सूत्रे। यद्यपि पुल्लिङ्गे क्रियते चेदपि भवितुमर्हति, परन्तु स्त्रीलिङ्गस्य एव ग्रहणं कृतं वर्तते इति कथयति। पुंसि चेत् तथा पुल्लिङ्गे चेत् तर्हि इदं यदन्तं निपातनं न भवति, अपि तु तत्र वार्याः इति ण्यन्तः एव प्रयोगः। वार्य इति शब्दः ण्यन्तः एव तत्र सिद्ध्यति इति भावः। वर्य इति अपरः कश्चन शब्दः अस्ति, सः प्रकारान्तरेण कदाचित् सिद्ध्येत् इति अहं चिन्तयामि। भवतु नाम इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयं तत्र अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति वह्यङ्करणं। सूत्रे वह्यम् इति प्रथमान्तं पदं भवति, करणम् इत्यपि प्रथमान्तं पदं भवति। यत् इति अनुवर्तते, धातोः प्रत्ययः परश्च इति च एते च अधिकाराः अत्र सम्बध्यन्ते। व्याख्याता अर्थं कथयति सूत्रस्य वहेः करणे यद् निपात्यते, यत् इति प्रत्ययः निपात्यते, अतः वह्यम् इति भवति। ण्यतोपवादः इति कथयति। वहन्ति अनेन वह्यं शकटं, वह्यं करणं भवति इति भावः। शकटं नाम येन वहनं क्रियते तद् इदं शकटं वह्यं वर्तते इति भावः। सम्यक्। यस्मिन् वस्तूनि संस्थाप्य नीयन्ते, प्राप्यन्ते इति। ततः दलकृत्यं कथयति मूले करणं किं वाह्यं वोढव्यम् इति। करणार्थः यदि न भवति तर्हि तु ण्यदेव भवति। अत्र ण्यति सति उपधः वृद्धिः भवति, अतः वाह्यम् इति भवति। तव्यति च वोढव्यम् इति च प्रयोगः भवति। सम्यक्। इति अयं वह्यङ्करणमिति सूत्रस्थः विशेषः भवति। अग्रिमं सूत्रम् अधुना पठामः। अर्यः स्वामिवैश्ययोः इति। अर्यः इति प्रथमान्तं भवति पदं, स्वामिवैश्ययोः इति षष्ठी नैव सप्तमी विभक्तेः द्विवचनान्तं भवति। स्वामी च वैश्यश्च, स्वामी वैश्यौ तयोः स्वामी वैश्ययोः इति इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। तत्र अचो यत् इत्यतः यत् धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तत्र मूले उच्यते ऋगतौ अस्माद्यत्, नाम ऋगतौ इति धातुः यः तस्मात् यत् इति प्रत्ययः भवति, नाम निपात्यते। अत्र व्याख्याता तदेव कथयति निपात्यते इति शेषः, नाम निपातनम् अत्र क्रियते इति भावः। ततः मूले उक्तं ण्यतोपवादः, नाम ण्यतः अयम् अपवादः वर्तते। अतः ऋहलोर्णित्, तत्र ऋ इति धातोः अपि ण्यत् स्यात् इत्युक्तं खलु। अतः परन्तु स्वाम्यर्थः वैश्यार्थश्च यदि अस्ति तर्हि तत्र
यदेव भवति इति भावः। अतः एव तत्र मूले उदाहृतम् अर्यस्वामी वैश्यो वा, नाम स्वामी यदि तस्य अपि अर्यः इति व्यवहारः, वैश्यः यदि तर्हि तस्यापि अर्यः इति व्यवहारः इति भावः। समीचीनं। ततः अग्रे तत्र उच्यते व्याख्यात्रा तु उक्तं ऋहलोः इति प्राप्तस्य णतः अपवादः इत्यर्थः। यति ऋकारस्य गुणेरपरत्वं तदाह अर्यस्वामी इति। मूले कथयति अनयोः किं नाम अनयोः अर्थयोः एव इति यदि नोच्येत तदुच्यते आर्यो ब्राह्मणः। ब्राह्मणार्थे अपि यः स्वामी नास्ति वैश्योऽपि नास्ति ब्राह्मणः अस्ति तत्रापि अर्यः इति अनिष्टः प्रयोगः स्यात्। परन्तु तत्र तु यत्नण्यदेव अपेक्षितः। अतः उक्तम् आर्यो ब्राह्मणः। कथयति ण्यति वृद्धौ रपरत्वमिति भावः। मूले च उक्तं प्राप्तव्यः इत्यर्थः। नाम ब्राह्मणः प्राप्तव्यः तन्नाम किमर्थं प्राप्तव्यः नाम यज्ञयागादीनाम् अनुष्ठानसिद्ध्यर्थम् अथवा ज्ञानप्राप्त्यर्थं। सम्यक् इति अयं कश्चन विशेषः अस्मिन् सूत्रे भवति अर्यस्वामी वैश्ययोः इति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते व्याख्याता इङ्गितं करोति उपसर्या। मूले पश्यामश्चेत् उपसर्या काल्या प्रजने इत्यस्ति। उपसर्या इति प्रथमान्तं भवति पदं, प्रथमाविभक्तेः एकवचनं। काल्या इत्यपि प्रथमान्तमेव भवति, प्रथमाविभक्तेः एकवचनान्तमेव भवति। प्रजने प्रजने इति सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं पदं भवति। समीचीनं। तत्र अत्रापि उपसर्या इति शब्दः निपात्यते। धातोः प्रत्ययः परश्च यत् इत्येतेषाम् अत्र अधिकारः अथवा अनुवर्तनं भवति इति भावः। व्याख्याता कथयति प्रजननं प्रजनो गर्भग्रहणं। प्रजननं प्रजनः अथवा प्रजननम् अथवा प्रजनः गर्भग्रहणं भवति इति भावः। सूत्रे प्रजनशब्दस्य अर्थं कथयन्नस्ति व्याख्याता कथयति भावे घञ् क्व प्रजनः इत्यत्र जनिवद्योश्चति वृद्धिनिषेधः। सम्यक्। कालः प्राप्तः अस्याः काल्या। काल्यशब्दस्यापि अर्थं कथयति कथयति तदस्य प्राप्तम् इति अनुवर्तमाने कालाद्यतिथि यत् तद्धितेषु एषा व्यवस्था अस्माभिः पठिता अस्ति। चेदित्यध्याहार्यम् एवं खलु। तदाह गर्भग्रहणे प्राप्तकाला चेत्। मूले पश्यन्तु गर्भग्रहणे प्राप्तकाला चेत् एवं खलु। व्याख्याता पूरयति सूत्रार्थं। गर्भग्रहणे प्राप्तकाला स्त्रीपशुव्यक्तिः विवक्षिता चेत् उपसर्या इति निपात्यते। सम्यक्। मूले उदाहृतं खलु उपसर्या गौः। व्याख्याता कथयति उपपूर्वात् सृधातोः यदिति फलितम् ण्यतोपवादः। अतः सृ गुणः भवति सर्य उपसर्य अदन्तलक्षणम् आश्रित्य टाप् भवति उपसर्या इति प्रयोगः तत्र साध्यते इति भावः। सम्यक्। ततः मूले स्पष्टतार्थमुक्तं गर्भाधानार्थं वृषभेण उपगन्तुं योग्या इत्यर्थः। तस्य इदानीं गर्भग्रहणकालः आसन्नः वर्तते। अतः वृषभेण उपगन्तुं वृषभेण तस्याः गर्भाधानं कर्तव्यम्। अतः तदर्थं सा योग्या वर्तते इति भावः। अग्रे दलकृत्यं प्रस्तौति मूले प्रजने काल्याः इति। प्रजने काल्या इति किम्? उपसर्याकाशी उपसार्याकाशी। अत्र तु काल्या प्रजने इति अर्थः नास्ति।
सामान्येन काश्याः उपसरणं कर्तव्यं तदेव कथयति अग्रे प्राप्तव्या इत्यर्थः। वयं मार्गे स्मः, काशीं प्रति गच्छन्तः स्मः, तदा कोऽपि पृच्छेत् किं प्राप्तव्यं, क्व गन्तव्यम् इति चेत् काशी उपसर्या वर्तते भोः, अतः तत्र वयं गच्छन्तः स्मः, तत्र गन्तव्यम् इति भावः। एवं खलु। इति कश्चन अत्रत्यः विशेषः। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं वर्तते अजर्यं सङ्गतम्। अजर्यम् इति प्रथमान्तं भवति, सङ्गतम् इत्यपि प्रथमान्तमेव भवति। सम्यक्। अत्रापि इदं निपातनमेव वर्तते। तत्र प्रकृते तदेव यत् इति धातोः प्रत्ययः परश्च एतेषाम् अनुवर्तनं भवति। व्याख्याता कथयति कर्तरि यदिति मूले पश्यन्तु। नै पूर्वात् जीर्यतेः कर्तरि यत् कथयति कर्तरीति वक्तव्यम् इति वाक्यं। यद्यपि कृत्यप्रत्ययः अयं यत् अत्र निपात्यमानः वर्तते, परन्तु निपातनवशात् अथवा वार्तिकं तत्र अस्ति कर्तरीति वक्तव्यं। न कर्तरि अत्र यत् प्रत्ययः निपात्यते अजर्यम् इत्यत्र। व्याख्याता अस्ति निपातनात् कर्तरीति, सत्यं तदेव, निपातनात् कर्तरीति लभ्यते इति तदाशयः। नाम वार्तिकद्वारा सः विषयः अस्माकं कृते स्पष्टतया उच्यते। नाम निपातनवशादेव प्रकृते कर्तरि यत् प्रत्ययः अस्माभिः बोध्यः इति भावः। एवं खलु। इति कश्चन अत्रत्यः विशेषः। ततः अग्रे कथयति सङ्गतमिति मूले उक्तं खलु। नै पूर्वात् जीर्यतेः, जीर्यतेः नाम दृशवयोहानो, नैव जृवयोहानो इति अस्ति खलु। कर्तरि यत् सङ्गतं चेत् विशेष्यं, सङ्गतमिति सूत्रे अस्ति खलु। सङ्गतं नाम सङ्गमः। एवं खलु। अग्रे कथयति नाम किमुक्तं मूले सङ्गतं चेत् विशेष्यम्। एवं यदि विशेष्यं सङ्गतं भवति तदा कस्य अजर्यम् इत्येतस्य इति भावः। न जीर्यति इति अजर्यं व्याख्याता कथयति। न जीर्यति इति अजर्यं न मित्रत्वम् इति शेषः। सङ्गतशब्देन अत्र मित्रत्वार्थः गम्यते। कथयति जरितृ न भवति इत्यर्थः। नाम मित्रत्वं जरितृ न भवति, जरितृ तृजन्तः प्रयोगः। सम्यक्। कथयति अत्र भट्टिप्रयोगमाह तेनेति मूले पश्यामः। किमुक्तवान्? तेन सङ्गतम् आर्येण रामाजर्यं कुरु द्रुतम् इति भट्टिः। तत्र अन्वयं कथयति व्याख्याता। हे राम, तेन आर्येण अजर्यम् अर्थात् अनश्वरं सङ्गतं सङ्गमं द्रुतं कुरु इत्यन्वयः इति रामायणप्रयोगः अथवा काव्य नैव भट्टिप्रयोगः एव अस्ति। सत्यं द्रुतं नाम शीघ्रं कुरु इति भावः। एवं खलु। तर्हि अत्रापि सङ्गतार्थः नाम सङ्गतम् इति विशेष्यं प्रसङ्गद्वारा अजर्यम् इत्येतस्य ज्ञायते। तद् मूले तु साक्षादेव अस्ति। तेन सङ्गतम् आर्येण राम अजर्यं कुरु द्रुतम् इति। नाम द्रुतं सङ्गतम् अजर्यं कुरु इति भावः। न जीर्यति इति अजीर्यं, न जीर्यति इति अजर्यम् इति यत्र सङ्गतार्थे निपात्यते इति भावः। सम्यक्। इदानीम् अत्र प्रयोगान्तरमपि विचार्यमाणं वर्तते। तद्वयम् अग्रिमे पाठे विचारयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते कृत्यप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः पुनः।